षष्टम संभाषण मिराण गृहागमनम अंब मम मिराणी आगता सी पिचय कारयामी आगछत आगतवती सर्वे नमस्कार एषः रमेशः एतस्य पिता वित्तकोषे कार्यं करोति का। सा नागतवती तस्याः अम्बायाः अस्वास्थ्यमस्ति एषा दिव्या अस्माकं गृहसमीपे एव वसति एतस्याः अम्बाम् अहम् जानामि सा प्रतिदिनं राघवेन्द्रमन्दिरं आगच्छति ऐषः आनन्दः सर्वान् सदा आनन्दयति कक्षायाम् अपि सर्वत्र प्रथमं स्थानं प्राप्नोति तं किरणं जानामि किरणा कथम् मौनेन स्थितवानुभवान मम केञ्चित् शिरोवेदना एशा मंगला एशा राधा एशा रोहिणी एशा कविता सा ज्योति सह कह भो अन्ते उपविष्टवान तस्य परिचयम् वदामि कुतः त्वरा सह एव अस्माकम् मुख्य शिक्षकस्य पुत्रः गोपालः अस्माकं गणप्रमुखः तस्य गुणकीर्तनं कर्तुम् एकं दिनं न पर्याप्तम् अम्ब भवती केवलं वचनेन एव मम मित्राणि प्रेषयति उत किमपि खादितुं ददाति अस्माकम् गृहम् दर्शयतु तावता अहम् खाद्यम् सज्जीकरिष्यामि मित्राणि एषा मम माता अन्नपूर्णा साक्षात् अन्नपूर्णेश्वरी आगच्छन्तु गृहम् सर्वं दर्शयामि एषः मम अध्ययन प्रकोष्ठः एषा पाकशाला दूरतः एव पश्यन्तु यतः अन्तः प्रवेशः अनुमतिं विना नास्ति एतत् प्रार्थनामन्दिरम् वयं सर्वे प्रातः सायं च मिलित्वा प्रार्थनां कुर्मः एषः विशालः सभामण्डपः अत्रैव विशेषदिनेषु कार्यक्रमः भवति एवम् अस्माकं लघुगृहम् सुव्यवस्थितगृहम् आगच्छन्तु उपाहारं स्वीकुर्मः